ईशानाम् जगतोस्य वेङ्कटपतेः विष्णोः पराम् प्रेयसीम् तद्वक्षस्थल नित्यवासरसिकाम् तच्छान्ति संवर्धिनीम् पद्मालङ्कृत पद्मासनस्थाम् श्रियम् वात्सल्यादि गुणोज्ज्वलाम् भगवतीं वन्दे जगन्मातरम् नमः श्रियै लोकधात्र्यै ब्रह्ममात्रे नमो नमः नमस्ते पद्मनेत्रायै पद्ममुख्यै नमो नमः प्रसन्नमुखपद्मायै पद्मकाञ्चै नमो नमः नमो बिल्ववनस्थायै विष्णुपत्न्यै नमो नमः विचित्रक्षौमधारिण्यै पृथुश्रोण्यै नमो नमः पक्वबिल्वफलापेन तुङ्गस्तन्यै नमो नमः करपादतले शुभे सरत्नाङ्गदकेयोर काञ्चीनूपुरुषोभिते यक्षकर्दमसंलिप्त सर्वाङ्गे कटकोज्ज्वले माङ्गल्याभरणैश्चित्रैः मुक्ताहारैर्विभूषिते ताटङ्कैरवतंसैश्च शोभमानमुखाम्बुजे पद्महस्ते नमस्तुभ्यम् प्रसीद हरिवल्लभे ऋग्रजुस्सामरूपायै विद्यायैते नमो नमः प्रसीदास्मान् कृपादृष्टिपातैः आलोकयाभिजे ॐ श्रियै नमः ॐ लोकधात्रे नमः ॐ ब्रह्ममात्रे नमः ॐ पद्मनेत्रायै नमः ॐ पद्ममुख्यै नमः ॐ प्रसन्नमुखपद्मायै नमः ॐ पद्मकान्त्यै नमः ॐ बिल्ववनस्थायै नमः ॐ विष्णुपत्न्यै नमः ॐ विचित्रक्षौमधारिण्यै नमः ॐ मृगुशश्रोण्यै नमः ॐ वबिल्वफलापीनतुङ्गस्तन्यै नमः ॐ सुरक्तपद्मपत्राभकरपादतलायै नमः ॐ शुभायै नमः ॐ सरत्नाङ्गदकेयूरकाञ्चीनूपुरशोभितायै नमः ॐ यक्षकर्दमसंलिप्तसर्वाङ्गायै नमः ॐ कटकोज्ज्वलाय नमः ॐ माङ्गल्याभरणैश्चित्रैर्मुक्ताहारैर्विभूषितायै नमः ॐ ताटङ्कैरवतंसैश्चशोभमानमुखाम्बुजायै नमः ॐ पद्महस्तायै नमः ॐ हरिवल्लभायै नमः ग्यजुस्सामरूपायै नमः ॐ विद्यायै नमः ॐ अभ्युजाय नमः नामभिः बिल्वपत्रैः लक्ष्म्यर्चनम् कुर्यात् सर्वाभीष्टसिद्धिर्भवति ईशानाम् जगतोस्य वेङ्कटपतेः विष्णोः पराम् प्रेयसीम् तद्वक्षस्थल नित्यवासरसिकाम् तच्छान्ति संवर्धिनीम् पद्मालङ्कृत पाणिपल्लवयुगाम् पद्मासनस्थाम् श्रियम् वात्सल्यादि गुणोज्ज्वलाम् भगवतीं वन्दे जगन्मातरम् नमः श्रियै लोकधात्र्यै ब्रह्ममात्रे नमो नमः नमस्ते पद्मनेत्रायै पद्ममुख्यै नमो नमः प्रसन्नमुखपद्मायै पद्मकाञ्चै नमो नमः नमो बिल्ववनस्थायै विष्णुपत्न्यै नमो नमः विचित्रक्षौमधारिण्यै पृथुश्रोण्यै नमो नमः पक्वबिल्वफलापेन तुङ्गस्तन्यै नमो नमः सुरक्तपद्मपत्राभकरपादतले शुभे सरत्नाङ्गदकेयूर काञ्चीनूपुरुशोभिते यक्षकर्दमसंलिप्त सर्वाङ्गे कटकोज्ज्वले माङ्गल्याभरणैश्चित्रैः मुक्ताहारैर्विभूषिते ताटङ्कैरवतंसैश्च शोभमानमुखाम्बुजे पद्महस्ते नमस्तुभ्यम् प्रसीद हरिवल्लभे ऋग्यजुस्सामरूपायै विद्यायैते नमो नमः प्रसीदास्मान् कृपा दृष्टिपातैः आलोकयाभिजे ॐ श्रियै नमः ॐ लोकधात्रे नमः ॐ ब्रह्ममात्रे नमः पद्मनेत्रायै नमः ॐ पद्ममुख्यै नमः ॐ प्रसन्नमुखपद्मायै नमः ॐ पद्मकान्त्यै नमः ॐ बिल्ववनस्थायै नमः ॐ विष्णुपत्न्यै नमः ॐ विचित्रक्षौमधारिण्यै नमः ॐ मृधुश्रोण्यै नमः Om oh,